अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। केन्द्रीय गृह सहकारिता मंत्री अमित शाह कुर्यात् गुजरात यात्रां। गांधीनगरे असौ सेंट्रल बैंक डिजिटल करेंसी इत्येताद्धृतायाः आधुनिक सरल सार्वजनिक वितरण व्यवस्थायाः शुभारम्भं कुर्यात्। म्यूनिक सिक्योरिटी इत्याख्यस्य सम्मेलनस्य अवधौ प्रथमवारम् अभवत् भारत जर्मनी जापान ब्राजील देशानां बहुपक्षीय वार्ता। विदेशमन्त्री डॉ एस जयशंकरः उक्तवान् भारत यूरोपीय मुक्त व्यापार सहमतौ सम्बन्धाः नूतनां दिशं प्राप्तवन्तः। केन्द्रीय मंत्रिमंडलीय उपवेशने त्रिस्भ्यः रेल परियोजनाभ्यः अनुमतिः। 1,00,000 कोटि रूप्यकाणाम् अर्बन चैलेंज फंड इत्येतत् आप्नोत् स्वीकृतिम्। स्टार्टअप इंडिया फंड ऑफ फंड्स इत्यस्य द्वितीयं चरणमपि स्वीकृतं गतम्। G20 वर्ल्ड कप इत्येतस्यां प्रतियोगितायाम् अद्य भारत-पाकिस्तान दलयोः भवेत् स्पर्धा। कोलंबो इत्यत्र KR प्रेमदास क्रीडाङ्गणे जायेत स्पर्धा। ऐतिहासिकी स्यात् इयं स्पर्धा। देशे सश्रद्धम् आचर्यमाणं महाशिवरात्रिपर्व। प्रातःकालादेव शिवमन्दिरेषु भक्ताः भगवतः जलाभिषेकं सन्ति कुर्वन्तः। प्रधानमंत्री नरेंद्र मोदी ह्यः असम राज्यस्य गुवाहाटी-नगरे विशालजनसभाम् एकां सम्बोधितवान्। तत्र असौ पूर्वोत्तरवर्ति राज्यानाम् उपेक्षार्थं कांग्रेस दलम् आलक्ष्य आरोपान् ख्यापितवान्। तेन उक्तं यत् पूर्वोत्तरवर्ति राज्यानि आर्थिकरूपेण आत्मनिर्भराणि कर्तुं भाजपादलप्रशासनस्य लक्ष्यमस्ति इति। जिस नॉर्थ ईस्ट को कांग्रेस ने हमेशा नजरअंदाज किया, हम उस नॉर्थ ईस्ट की भक्ति भाव से सेवा कर रहे हैं। नॉर्थ ईस्ट हमारे लिए अष्टलक्ष्मी है। इस वर्ष का बजट अष्टलक्ष्मी के लिए बीजेपी एनडीए के विजन को और मजबूती देने वाला है। बजट में बहुत अधिक फोकस नॉर्थ ईस्ट को आर्थिक रूप से आत्मनिर्भर बनाने पर है। इस साल असम को टैक्स की हिस्सेदारी के रूप में लगभग 50,000 करोड़ रुपए मिलने वाले हैं। एतदवसरे प्रधानमन्त्रिणा कांग्रेस दलं भारतमातुः तिरस्कारार्थमपि आरोपितम्। अनेन उक्तं यत् कांग्रेस दलीयाः जनाः ससाहसं निर्णयान् न कुर्वन्ति, केवलं वक्तव्यानि एव प्रकाशयन्ति इति। अभी आपने भारत की ये शक्ति ऑपरेशन सिंदूर में भी देखी है। लेकिन साथियों, मैं आपसे जानना चाहता हूं, क्या कभी कांग्रेस से हम देश हित के लिए इतनी हिम्मत के साथ फैसले करने की ताकत थी क्या? वो कर सकते थे क्या? वो ज्यादा से ज्यादा बयान दे सकते हैं, वो कुछ नहीं कर सकते। जो कांग्रेस भारत को राष्ट्र मानने से भी इनकार करती हो, जो सवाल करते हैं कि मां भारती क्या होती है, जो मां भारती के नाम तक से परहेज करती हो, जो मां भारती के प्रति जरा सा सम्मान तक नहीं दिखाते, वो कांग्रेस कभी भारत का भला नहीं कर सकती।
संबोधनावधौ प्रधानमंत्री नरेंद्र मोदी कांग्रेस दलस्य शासनकाले असमराज्ये व्याप्तस्य अशान्तवातावरणस्य उल्लेखम् अपि कृतवान्। तेन उक्तं यत् असमराज्ये प्रतिवर्षं प्रायः सहस्राधिकाः जनाः हिंसायां म्रियन्ते स्म। तत्र अद्यत्वे हिंसापराः घटनाः न्यूनाः भवन्ति इति। केंद्रीय मंत्रिमंडलेन दिल्ली हरियाणा महाराष्ट्र कर्नाटक इत्येतेषां राज्यानां 12 जनपदेषु 79,300 किलोमीटर परिमितान् दैर्घ्यान् अतिरिक्तान् रेलमार्गान् प्रसारयितुं तिसृभ्यः परियोजनाभ्यः स्वीकृतिः प्रदत्ता। अस्मिन् निर्णये प्रसन्नतां प्रकटयन् प्रधानमन्त्री मोदी स्वकीये सामाजिकसञ्जालपटले एक्स इत्यत्र लिखितवान्। तिसृभ्यः बहुपरीक्षणयुताभ्यः परियोजनाभ्यः मन्त्रिमण्डलीयेन अनुमोदनेन दिल्ली हरियाणा महाराष्ट्र कर्नाटक राज्यानां विभिन्न जनपदानां रेलमार्गसम्पर्कः रेलसञ्चारतन्त्रं च सुदृढतरं भविष्यति। व्यवस्थादिव्ययः न्यूनीभविष्यति। अस्माकं च युवकेभ्यः वृत्त्यवसराः सम्भविष्यन्ति इति। केंद्रीय गृहमंत्री अमित शाहः अद्य गुजरात राज्यस्य यात्रां कुर्यात्। एतदवसरे असौ अनेकेषु कार्यक्रमेषु प्रतिभागितां कुर्यात्। तत्र असौ गान्धीनगरस्य महात्मा मंदिर कन्वेंशन सेंटर इत्यत्र सेंट्रल बैंक डिजिटल करेंसी इत्याधृतायाः अद्यतन सरल सार्वजनिक वितरण व्यवस्थायाः शुभारम्भं कुर्यात्। ततः सायंकाले असौ वडोदरा नगरे सूरसागर तालाब इत्यत्र स्थितस्य श्री सर्वेश्वर महादेवस्य स्वर्णलेपितप्रतिमायाः अनावरणं कुर्यात्। अथ तत्रैव आरार्तिक्यक्रमस्य च उद्घाटनं कुर्यात्। केंद्रीय मंत्री भाजपा नेता च अमित शाहः पुदुचेरी प्रवासक्रमे एकां जनसभां सम्बोधितवान्। सम्बोधनक्रमे असौ कांग्रेस दलं तत्र भृशं तर्जितवान्। असौ उक्तवान् एतस्मिन् प्रदेशे कांग्रेस प्रशासनेन अतिभ्रष्टाचारः अव्यवस्थाः च कृताः आसन्। परं राष्ट्रीय जनतांत्रिक संयुत्याः प्रशासनेन पुदुचेरी इत्यत्र भ्रष्टाचारः समाप्तप्रायः कृतः। आगामि 5 वर्षेषु पुदुचेरी इत्येतं प्रदेशं विकसितं कर्तुम् अस्मत् प्रशासनं समर्पितं भविष्यति इत्यपि असौ उद्घोषितवान्। जर्मनी देशे प्रवर्तमाने म्यूनिक् सिक्योरिटी कॉन्फ्रेंस इत्येतस्मिन् सम्मेलने प्रथमवारं भारत जर्मनी जापान ब्राजील इत्येतेषां मध्ये बहुपक्षीयवार्ता आयोजितं गता, यत्र परिष्कारवादिषु बहुपक्षवादेषु चर्चा अभवत्। एतस्मिन् सम्मेलने भारतपक्षतः विदेशमन्त्री डॉक्टर एस जयशंकरः उपस्थितः अभवत्। असौ म्यूनिक् इत्यत्र जर्मनी देशस्य विदेशमन्त्रिणा जोहान वेडफुल इत्यमुना सह सत्र चर्चायां प्रतिभागितां कृतवान्। तत्र विदेशमन्त्री उक्तवान् यत् यूरोप इत्येतेन विशेषेण जर्मनी देशेन भारतस्य सम्बन्धानां सम्पूर्णक्षमता अधुना यावत् उपयोगे न आगता। चांसलर मर्ज इत्यस्य भारतयात्रया भारत यूरोप मुक्त व्यापार सन्धिना FTA इत्येतेन च सम्बन्धेभ्यः नवीनदिशा प्रदत्ता इति। उत्तराखंड राज्यस्य मुख्यमंत्री पुष्कर सिंह धामी, केंद्रीय स्वास्थ्य मंत्री JP नड्डा च देहरादून स्थितस्य स्वामीराम हिमालयन विश्वविद्यालयस्य 8म दीक्षांत समारोहे प्रतिभागितां कृतवन्तौ। समारोहे केंद्रीय स्वास्थ्य मंत्रिणः विशेषस्वागतं सम्माननं च अभवत्। एतदवसरे केंद्रीय स्वास्थ्य मंत्री विश्वविद्यालयस्य छात्रेभ्यः तेषाम् उज्ज्वल भविष्याय शुभकामनाः प्रदत्तवान्। तत्र असौ शिक्षायाः महत्त्वं प्रकाशयन् समाजे परिवर्तनानि आनेतुं छात्रान् प्रेरितवान्। दिल्ल्यां श्वः प्रभृति अर्थात् फेब्रुवरी मासस्य 16 दिनाङ्कात् 20 दिनाङ्कं यावत् भारत AI इम्पैक्ट समिट 2026 इत्येतस्य कृत्रिमबुद्धिमत्तापरस्य शिखरसम्मेलनस्य आयोजनं करिष्यते। एतस्य विशिष्टसम्मेलनस्य विषये संस्कृतिमन्त्रालयस्य सचिवः उक्तवान् यत् एतस्य आयोजनं मन्त्रालयेन सह समस्तसांस्कृतिकक्षेत्रस्य कृते अपि विशिष्टमस्ति। एतत् सम्मेलनम् अन्ताराष्ट्रियसहयोगं, नवाचारं, सांस्कृतिकविनिमयं च वर्धयिष्यति इत्यपि संस्कृतिमन्त्रालयीयः सचिवः संसूचितवान्। T20 वर्ल्ड कप इत्येतस्यां हि प्रतियोगितायाम् अद्य भारत-पाकिस्तान-दलयोः स्पर्धा संकल्पिता अस्ति। कोलंबो इत्यत्र KR प्रेमदास क्रीडाङ्गणे एषा स्पर्धा जायेत। वस्तुतः सम्माननम्, उत्साहः, इतिहासः च साधयेत् एषा स्पर्धा इति अवधातव्यः विषयः।
फाल्गुन मासस्य कृष्णपक्षस्य चतुर्दश्यां तिथौ अद्य महाशिवरात्रिपर्व आचर्यमाणमस्ति। व्रतराजः भवति एषः इति विद्वद्भिः उच्यते। एतद्दिनं शिवभक्तेभ्यः अत्यन्तं विशिष्टं भवति। एतस्मादेव अद्य समस्तदेशे प्रातःकालादेव मन्दिरेषु प्रभूतसंख्यायां सहृदयिनः शिवभक्ताः परमशिवस्य जलाभिषेकं कुर्वन्तः शुक्लयजुर्वेदीयमन्त्रान् शृण्वन्तः सन्ति। मान्यता अस्ति यत् एतस्मिन् शुभावसरे बिल्वपत्र दुग्ध मधुचन्दनादिपदार्थैः शिवलिङ्गस्य अर्चनेन साधकानां भक्तानां वा दुःखानि नश्यन्ति। सहैव जलाभिषेकेन महादेवः प्रसन्नः भूत्वा स्वकृपाप्रसादं वितरति इति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।